हिरण्योरणां हरणीं स्वर्णरजतश्चजा चन्द्रामृण्मयीं लक्ष्मीं जातवेतो ममावः तां मा भगो जातवेतो लक्ष्मीमनवहामिनीः यस्यामृण्यं प्रपूतं कापो दशस्वान् विन्देयं पुरुजानः अश्य पूर्वां ततमद्यामस्ति नाथप्रबोधिनि तं देवीं वशये श्रीमार्देवी सुकृता तां सुधिस्मितामृण्यप्राकारां मात्रां ज्वलन्तीन्द्रोक्तां कर्पयन्ति पद्मे स्थितां पद्मवर्णां ज्ञापसुर्ये श्रियं चन्द्रां प्रभासामितां ज्वलन्तीं श्रियं लोके देवोत्तामदारा पद्मिनीमीश्वरकिरणम् अहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वं प्रणे आदित्यवर्णे तपजोतिजातो वनस्पतस्तवक्षे तपल्वः यस्य फलानि तपजो चन्द्रमायाधराय वैदु अलक्ष्मी उवैदु मां दिविजका गीता च मणिनाशः प्रादर्बोधोत्तराश्रेष्मं कीर्तं प्रदं तदाद मे सुद्विभाषमलां ज्येष्ठां लक्ष्मी नश्यताम्यहं प्रबोधमश्वन्द सर्वां नर्तते मे ग्रहा गन्धद्वारान्तराक्षां नित्यभुक्तां कर्षिणी ईश्वरीं सर्वभूतानां त्यामहव्ये श्रियं मनसः काममाकुतं वाच्यत्यं महीमहे पशूनाहं रूपमस्मै श्रीचर्यतामशे कृतमेन प्रजाभूतामीशं वपकर्तमा श्रियं वाचे मे कुडे मातरं पद्ममालिनी आपस्सन्तु सद्वीलवशमे गृहे विषद्देवी मातरं श्रियं वाचे मे कुडे आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां रण्महीं लक्ष्मीं जातवेताम् अमावः आर्द्रां यकरणीमष्टीं सुरणां हेममालिनी चूर्यां रण्मयीं लक्ष्मीं जातवेताम् अमावः तां मावहो जातवेतो लक्ष्मीमनवहामिनीः यस्यामरण्यं प्रबोधं कावो दशोऽस्मान् विन्देयं पुरुजानः पद्मप्रिये पद्मविपद्मस्ते पद्मालये पद्मदलायदाक्षि विश्वप्रिये विष्णुनूपूरे तं पादपद्मं मयि सन्निधत्वा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ओम्।